दशमस्कन्धः अथाष्टपञ्चाशत्तमोऽध्यायः 58th chapter रागं करहरप्रिया श्रीशुक उवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः दृष्ट्वा तमागतं पार्थ मुकुन्दं अखिलेश्वरम् तस्तु युगपद्वीराः प्राणामुख्यमिव आगतम् परिष्वज्याच्युतं वीराङ्गसङ्गहतैन सह सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः युधिष्ठिरस्य भीमस्य कृत्वा बाधाभिवन्दनं फाल्गुनं परिरभ्यात यमाभ्यां चाभिवन्दितः परमासन आसीनं कृष्णाकृष्णमनन्दिता नवोढा व्रीडिता किञ्चित् शनैः एत्याभ्यवन्दत तथैव सात्यकिः पार्थैः पूजितश्चाभिवन्दितः निशसादासने च पूजिता पर्युपासत कृतां समागत्य कृताभिवादनः तयातिहार्दाद्रदिशा विलम्बितः आपृष्टवान् तान् कुशलं सहस्नुषा पितृष्वसारं परिपृष्टबान्धवः तमाह प्रेम वैक्लव्य रुद्धकण्ठाश्रुलोचना स्मरन्ती तान् बहून् क्लेशान् क्लेशापायात्मदर्शनम् तदैव कुशलं नोपोत सनाथास्ते कृता वयम् ज्ञातीन्न स्मरता कृष्ण भ्राता मे प्रेषितत्वया अतेऽस्ति स्वपरभ्रान्तिः विश्वस्य सुहृदात्मनः तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः युधिष्ठिर उवाच किं न आचरितं श्रेयः न वेदाहं मदीश्वर योगेश्वराणां दुर्दर्शो यन्नो दृष्टः किमेधसा इति वैवार्षिकान्मासा राज्ञासोऽभ्यर्थिता सुखम् जनयन्नयनानन्दमिन्द्रप्रस्थौ कसां विभुः एकदा रथमारुह्य विषयो वानरध्वजम् गाण्डीवं धनुरादाय तूणौ चाक्षयसायकौ साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं वनम् बहुव्यालमृगाकीर्णं प्राविशत्परवीरः तत्राविद्यक्षणे व्याघ्रान् सूकरान् महिषान् रुरोन् शरभान् गवयान् खड्गान् हरिणान् शशल्लकान् तान्योकिङ्करानाज्ञे मेध्यान् पर्वणि उपागते तृत्परीतः परिश्रान्तो बीभत्सुः यमुनामगात् तत्रोपस्पृश्य विशदं पीत्वा वारिमहारतौ कृष्णो ददृशतुः कन्यां चरन्तीं चारुदर्शना ताम् आसाद्य वरारोहां सुद्विजां रुचिराननाम् पप्रच्छ प्रेषितः सख्या फाल्गुनः प्रवदोत्तमा का त्वं कस्यासि शुश्रोणे कुतोऽसि किं चिकीर्षसि मन्ये त्वां पतिमिच्छन्तीं सर्वं कथय शोभने कालिन्द्युवाच हं देवस्य सवितुः दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममास्थिता नान्यं पतिं वृणे वीर तमृते श्रीनिकेतनं दृश्यता मे स भगवान् मुकुन्दः अनाथ संश्रयः कालिन्दी इति समाख्याता वसामि यमुना जले निर्मिते भवने पित्रा यावद् अच्युतदर्शनम् तावदद्गुडाकेशो वासुदेवाय सोपिता रथमारोप्य तद्विद्वान् धर्मराजमुपागमत् यदैव कृष्णसन्दिष्टः पार्थानां परमाद्भुतम् कारयामास नगरं विचित्रं विश्वकर्मणा भगवान् तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये खाण्डवं दातुम् अर्जुनस्यास्य सारथिः सो अग्निः तुष्टो धनुरदात् हयाश्वेतान् रथं नृप अर्जुनायाक्षणौ अक्षयो तूणौ वर्म चाभेद्यमस्त्रिभिः मयश्च मोचितो वह्नेगे सभां सख्य उपाहरत् सतेन समनुज्ञातः सुहृद्भिश्चानुमोदितः आययौ द्वारकां भूयः सात्यकिः प्रमुखैर्वृतः तोपयेमे कालिन्दीं सुकन्यर्भिक्ष ऊर्जिते वितन्नन् परमानन्दं स्वानां परममङ्गलम् विन्दानुविन्दौ आवन्त्यो दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां यशेदता राजादिदेव्यास्तनया मित्रविन्दां दृष्पसुः प्रसख्य कृतवान् कृष्णः राजन् राज्ञा प्रपश्यता नग्नजिन्नाम कौसल्य आसीद् राजादिदान्मिकः
तस्य सत्याभवत्कन्या देवी नग्नजिती नृप रतांशे कुलनृपावोढुम् अजित्वा सप्तगोवृषान् तीक्ष्णशृङ्गान् सुदुर्दर्शान् वीरगन्धा सहान् खलान् तां श्रुत्वा वृषजिल्लभ्याम् भगवान् सात्वतापतिः जगाम कौसल्यपुरं सैन्येन महतावृतः स कौसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः परं विलोक्याभिवतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिशोमलाः करोतु सत्या यदि मे धृतो व्रतैः यत्पादपङ्कजरदः शिरसा विवर्ते श्रीरब्जजस्वगिरिशः सह लोकपालैः लीलातनु स्वकृत सेतु परीप्सयेषः काले ददत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किम् अल्पकः श्रीशुकौ उवाच तमाग भगवान् हृष्टः कृतासन परिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन श्रीभगवानुवाच नरेन्द्रयाज्ञा कविभिर्विगर्हिता राजन्यबद्धो निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदा वयम् राजोवाच कोऽन्यस्तेऽभ्यधिको नाथ कन्यावर इह ईप्सितः नैकधार्नो यस्याङ्गे श्रीर्वसति अनपायिने किन्तु अस्माभिः कृतः पूर्वं समयस्तात्वदर्शव पुंसां वीर्य परीक्षार्थं कन्यावर परीप्सया सप्तैते गोवृषा वीर दुर्दान्ता दुरवग्रहाः एते भग्नाः सुखको भिन्नगात्रा नृपात्मजाः यदि मे निगृहीता स्युः त्वयेव यदुनन्दन वरो भवानभिमतो दुहितुर्मे श्रियः पते एवं समयमाकर्ण्य बद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यालीलयैव तान् बद्ध्वा तान्दामविशौर्ये भक्तदर्पान् हतोजसः यकर्षल्लीलया बद्धान् बालो दारुमयान् यथा ततः प्रीतसुतां राजा ददौ कृष्णाय विस्मितः तां प्रत्यगृह्णात् भगवान् विधिवत् सदृशीं प्रभुः राजपत्यस्य दुहितुः कृष्णं लब्ध्वा प्रियं पतिम् लेभिरे परमानन्दं जातश्च परमोत्सवः शङ्खभेर्यानकानेदुः गीतवाद्यद्विजाशिषः नार्यप्रमुदिताः सुवासहस्रगलङ्कृताः दशधेनुसहस्राणि पारिवर्गमदातिभुः युवतीनां 3,000 निष्कग्रीव सुवाससा नवनागसहस्राणि नागाच्छतगुणान् तथाच्छतगुणान् अश्वान् अश्वाच्छतगुणान् नरान् दम्पतीरतमारोप्य महत्या सेनया वृतौ स्नेह प्रक्लिन्न हृदयः यापयामास कौसलः श्रुत्वैतदुर्गूपानयन्तं पदि कन्यकामग्नवीर्याः सुदुर्मर्षा यदुभिः गोवृषैः पुरा दानस्य शरव्रातान् बन्धुप्रियकृदर्जुनः गाण्डीवी कालयामास सिंहक्षुद्रमृगाणिव पारिबर्हमुपागृह्य द्वारकामीत्य सत्यया रेमे यदूनां वृषभः भगवान् देवकीसुतः सकीर्ते सुतां भद्रां पयेमे तृष्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णः संवर्धनादिभिः सुतागां च मद्राधिपतेः लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः स सुपर्णः सुतामिव अन्याश्चैवं विधा भार्याः कृष्णस्यासन् सहस्रशः औमं हत्वा तन्निरोधात् आकृताः चारुदर्शनाः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिषी उद्वाहो नाम 85तमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।